हार्दिकम् अभिनन्दनं च करोमि। अध्यक्षचरणाः अत्र सन्ति अस्माकं मित्राणि डॉक्टर सर्वेश कुमार सर्वमहाभागाः अस्य कार्यक्रमस्य अध्यक्षाः सन्ति। अस्मिन् फेसबुक पेज माध्यमेन आयोजिते कवि समवाये तत्र भवतां कवीनां सुस्वागतम्। सर्वप्रथमं मनसि एकः विचारः आगच्छति कथं संस्कृतस्य प्रचार प्रसारो भवेत् इति धिया विचिन्त्य एषः कार्यक्रमः कल्पितः। महोदयाः यथा अस्माकं कस्मिंश्चित् अपि कार्यक्रमे नियमः अस्ति, तो स्वीयां परंपराम् अनुसरन् सर्वप्रथमं वाग्देवतां संस्मृत्य संस्मरणं कृत्वा कार्यक्रमस्य आरम्भं करोमि। संगच्छध्वं संवदध्वं संवो मनांसि जानतां देवाभागं यथा पूर्वे संजानाना उपासते वागरथा विव संपृक्तौ वागरथ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। काव्यस्य का प्रासंगिकता अस्मिन् विषये किंचित् वक्तव्यम् अस्ति। तदनन्तरं समागतानां कवीनां परिचयः भविष्यति। शब्दार्थौ कथितौ काव्यं सगुणौ दोषविच्युतौ श्रोत्रपेयं सुधातुल्यं काव्यशास्त्र विचक्षणैः नौमिषं सुकविं यस्मिन् काव्यां पुनः प्रजायते विदुषां येन चित्तं वै विशेषानन्दपूरितम्। महोदयः यस्मिन् समाहितं सर्वं ज्ञानं विज्ञानमद्भुतं चिदानन्दस्य यद्दात्री तत्काव्यं सेवतां परम्। धन्याः वयं प्रपास्यामः कवीनाम् अघभावनं छन्दोभिर्विविधैः स्यूतमलङ्कार विपुंसितम्। अस्मिन् कवि समवाये चत्वारः कवयः सन्ति अस्मिन् फेसबुक पटले। तत्र प्रथमस्तावत् अस्माकं मध्ये समागताः सन्ति मित्रवर्यः डॉक्टर विपिन कुमार द्विवेदी महाशयाः। पद्येनेकेन आकारयामि मित्रमणिं। ते स्वहं प्रथमं विज्ञं काव्यलोकविहारिणं द्विवेदी विदितं भव्यं काव्यपाठाय संब्रुवे कविता कामिनी दिव्या ते महाभाग सर्वदा श्रोत्रीणां हृदये नित्यं तिष्ठति बिभ्रति रसम्। श्रोत्रीणां हृदयः नित्यं तिष्ठति। एषः कविः अस्माकं मध्ये समागताः सन्ति मित्रमणयः डॉक्टर विपिन कुमार द्विवेदी महाभागाः। सादरं प्रार्थ्यन्ते काव्यपाठाय अस्मान् कृतार्थयन्तु इति। डॉक्टर विपिन कुमार द्विवेदी महाशयाः श्रोष्यन्ति भवन्तः। धन्यवादाः अस्माकं मित्रं सुधीवरः और साहित्य शास्त्र मर्मज्ञः
यथा नाम तथा एव कार्यं यस्य विद्यते तथा अस्माकीनं मित्रं भवान् सुशील महोदयः भवतां कवितां श्रुत्वा मुमोदीति मे मनः। अतीव हृदयावर्जिका कविता भवद्भिः श्राविता। तर्हि कार्यक्रमे अस्मिन् समुपस्थिताः अस्य कार्यक्रमस्य अध्यक्षमहोदयाः, सुधीवराः, शिक्षाशास्त्रमर्मज्ञाः, संस्कृतसम्भाषणकार्ये सततनिरताः, सर्वत्रैव संस्कृतप्रचाराय प्रसाराय बद्धपरिकराः अस्माकं सुहृद्वराः डॉक्टर परमेश कुमार शर्मा महोदयाः कार्यक्रमे अस्मिन् समवेताः साहित्यशास्त्रेषु कृतभूरिपरिश्रमाः अनेके विद्वांसः कवयः ये विविधेषु विश्वविद्यालयेषु नैकानि पदानि विभूषयन्ति तादृशाः कविचूडामणयः अत्र समुपस्थिताः सन्ति। अस्माकं प्रियमित्रं डॉक्टर हेमचंद्र बेलवालः। तेषां विषये किमपि वक्तुं न शक्नोमि, यद् वक्तुं शक्नोमि तद् अल्पमेव वर्तते। तेन सह अपि अस्माकं सन्ति सुहृद्वरः पंकज महोदयः। एतेपि अतीव विद्वांसः सन्ति। अस्माकं सहैव विद्यन्ते श्री गंगाधर महोदयः। एते संस्कृतम् अतिरिच्य हिंदी भाषायामपि कवितां कुर्वन्ति। अतः महत् सौभाग्यं विद्यते अद्य वयं संस्कृत प्रदेशमाध्यमेन समवेताः। इदानीं कवितां भवतां समेषां प्रस्तौमि। भवन्तः जानन्ति मातरं सरस्वतीं विना किमपि न प्रवर्तते अस्मिन् लोके। सा ज्ञानस्य अधिष्ठात्र देवी वर्तते। तत्पूर्वम् अहं सर्वान् कवीन् नमस्कृत्य मातुः सरस्वत्याः कृते शार्दूल विक्रीडित वृत्तेन रचितम् इदं मंगलाचरणं मया प्रस्तूयते। शोभनं शोभनं श्रावयन्तु। सर्वेभ्यः प्रददाति दुर्लभसरो येन स्थितिः प्राणिनां सा माता भवभोगदा सुखकरी श्रेयोधरा भारती। हंसस्था विहसन् मनोहर मुखा हंसस्था विहसन् मनोहर मुखा वीणां करे बिभ्रति ध्वान्तस्याखिलनाशनं हि जगतः कुर्यात् सदा शारदा कुर्यात् सदा शारदा। सा शारदा अस्माकं समीषां सुधीवराणां कविजनानां ध्वान्तं तमः विनाशयेत् इति कामयन् अहम् अद्यतनं काव्यपाठं भवतां समीषां पुरतः विदधामि करोमि। श्रूयताम्। भवन्तः जानन्ति वर्तमान काले मनुजेषु धनस्य तृष्णा अतीव विवर्धिता वर्तते। जनाः धनम् अर्जयितुम् अनेकान् मार्गान् अनुसरन्ति। अनुचितः मार्गः उचितः मार्गः वा भवेत्, ते किमपि न पश्यन्ति। अतः धनतृष्णायाः पुरतः सम्बन्धाः विगताः। तत्र मानवता गता वर्तते।
तादृशं किमपि अस्तित्वं नैव दृश्यते तत्र सम्बन्धानां परस्पर तत्र भावानां स्थितिः विलुप्ता इव दृश्यते। अतः सिकर्णी छन्दसा मया कानिचित् पद्यानि रचितानि तानि पद्यानि भवतां समेषां पुरतः पृष्ठामि। प्रथमं तावत् सादुल् विकीर्णवृत्तेन रचितं पद्यद्वयं तृष्णाः मनुजेषु संभयकरी तृष्णाः मनुजेषु संभयकरी द्रव्यस्य संवर्धिता नीत्या नैव चलन्ति तुष्टशरणा वग्रे सरा साम्प्रतम् सम्बन्धा विगता प्ररोदितितराम् नीतिर्मनोर्मञ्जुला हा हा किं न चरन्ति दुर्नय परम् कार्यं धनाप्तौ नराः वो कार्यं शोभना धनाप्तौ साधु नराः साधु साधु इतोपि जनाः किं किं साधु कुर्वन्ति धनाप्तये पश्यन्तु कस्मात् तच्च मिलेद्धि चिन्तनपरा द्रव्यं कथं मिलेत् केन मार्गेण मिलेत् वयं कीदृशं सम्बन्धं विनाश्य अग्रे गच्छामः तद् विषये इदानीं जनाः चिन्तनपराः वर्तन्ते। पश्यन्तु कस्मात् तच्च मिलेद्धि चिन्तनपराः सर्वाधिकाः मानवाः क्रूराः लुण्ठनमृत्तिकाः विदलकाः स्वार्थाप्तये संरताः द्रव्येनैव महान्निति प्रमनुते द्रव्येनैव महान्निति प्रमनुते नान्यै गुणैः लौकिकैः तृष्णां संत्यज तस्य मानव इमाम् गोविन्द नाम स्मर गोविन्द नाम स्मर गोविन्द नाम स्मर महोदय साधु साधु तृष्णां संत्यज तस्य मानव इमाम् गोविन्द नाम स्मर। पश्यन्तु पुनश्च कीदृशी तृष्णा वर्तते शिखरणी वृत्तेन प्रस्तावना यदा दृष्टिर्गवे यदा दृष्टिर्गवे वसते मनुजानां प्रतिफलम् तदानिष्टं कार्यं भवति नितरां नीतिनिगतम् रमन्ते हिंसाः सकलकलहास्तत्र कुनयाः अहंकारो नित्यं नयनयुगलेन त्यतितराम् अहंकारो नित्यं नयनयुगलेन त्यतितराम् यदा तृष्णा मनुजानां हृदये भवति तदा परिणामः कः अहंकारो नित्यं नयनयुगलेन त्यतितराम्। पुनः पश्यन्तु कीदृशी इयं तृष्णा भवति
इदानीं प्रस्तौमि भवतां समेषां पुरतः अहं सम्प्रति तृष्णा विषये तत्र काव्यं प्रस्तुतवान्। सम्प्रति अहं भगवतः शिवस्य विषये, यतोहि भवन्तः जानन्ति एव भगवान् शिवः ज्ञानस्य देवः सर्वकल्याणसम्पादकः वर्तते एवं सर्वकल्याणसाधकः विद्यते। अतः भगवतः शिवस्य अर्चना वस्तुतः अस्माभिः करणीया एव, यतोहि अयं कार्यक्रमः सुसफलः भवेत्। सुसफला भवेत् तदर्थम् अहं तत्र प्रस्तौमि शिखरणीवृत्तेन रचितं पद्यद्वयम्। न भोगं लोकानाम् अभिलषति चेतो मम मनाक्, न सम्पत्तिं काञ्चिन् न च विविधमाणिक्यनिचयम्, गजास्वौ नो श्रेष्ठौ न च रजत हेम्नोर्बहुनिधीन्, सदेश्यं ते नित्यं सदा इष्यं, सदेश्यं ते नित्यं शिवपद सरोज प्रभजनम्, सदेश्यं ते नित्यं शिवपद सरोज प्रभजनम्। पुनश्च न संयाचे धान्यं न हि वरपदं लोकविश्रुतं, न मानं विज्ञानं न च सुतकलत्रे न हि यशः, न प्रीतिं कीर्तिं न हि कीर्तिं प्रीतिं न च धवलरीतिं स्वमनसा, सदा याचे शम्भो तव पद समर्चां प्रतिफलम्, सदा याचे शम्भो तव पद समर्चां प्रतिफलम्, तव पद समर्चां प्रतिफलम्। अस्तु, इदानीं समयः कदाचित् मया अधिकः नीतः, क्षम्यताम् एष जनः। इदानीं स्वकीयं तत्र काव्यपाठम् इदानीं विरमामि। धन्यवादाः संयोजक महोदयाय, पुनश्च समेभ्यः श्रोतृभ्यः ये सम्यक् प्रकारेण श्रुतवन्तः तेषां समेषां कृते अहं धन्यवाद ज्ञापन पुरस्सरं तत्र विरमामि। धन्यवादः। बहुशोभनं सुशील जी आप अनम्यूट कर लीजिए, अनम्यूट। आमाम। हाँ हाँ अब आ रहे, ठीक है।
अस्तु धन्यवादाः सन्ति अस्माकं मित्रमणयः डॉक्टर विपिन कुमार द्विवेदी महोदयाः बहु उत्तमतया अस्माभिः प्रस्तुतं स्वकीयं काव्यपाठं। सर्वप्रथमं वाग्देव्याः स्तुतिपरकं, तदनन्तरं तृष्णाविषये बहु उत्तमतया भवन्तः श्रावितं, तदनन्तरं भगवतः शिवस्य आराधना कृता। अस्माकं मध्ये द्वितीय कविरूपेण समागताः सन्ति अस्माकं मित्राणि डॉक्टर हेमचंद्र बेलवाल महोदयाः। एते महोदयाः उत्तराखण्डे विहरन्ति कानन कुंजे हिमशिखरे वा। एते महाशयाः काव्य रसधारा प्रवाहिताः अस्माकं मध्ये कुर्वन्तु इति धिया विचिन्त्य अहं तान् प्रार्थयामि पद्यद्वयेन। हेमचंद्र महाभागो देवभूमि निवासकः, कविता वनिता करता लोक हृदय नंदकः। कविता यस्य वै पेया नरी नृत्यति मंजुला, जिह्वाग्रे सुसतां नित्यं काव्यपाठाय तं ब्रुवे। जिह्वाग्रे सुसतां नित्यं काव्यपाठाय तं ब्रुवे। अस्माकं मध्ये विराजन्ते श्री हेमचंद्र बेलवाल महोदयाः। आदरेण अहम् आह्वयामि काव्यपाठाय श्री हेमचंद्र बेलवाल महोदया। ध्वनि श्रूयते खलु? ध्वनि आगच्छति महोदय? हाँ, आगच्छति आगच्छति। हाँ, हेमचंद्र बेलवाल महाशयाः सन्ति अस्माकं मध्ये। तकनीकी समस्या प्रतिभाति, इदानीं बहिर्गतः महोदय। बहिर्गतः तो अस्माकं मध्ये सुशील महोदय, आमाम् अस्माकं मध्ये सन्ति श्री गंगाधर महोदयः। आमामाम्। हाँ, तो काव्यपाठः इदानीं विद्यते। आम्, तो अस्माकं मध्ये अस्माकं गुरुवर्याः विद्वत्तल्लजाः मातृभाषा मूर्धन्याः श्री गंगाधर सिंह महोदयाः विराजन्ते। सादरं प्रार्थ्यन्ते काव्यपाठाय पद्यद्वयेन। अस्माकं मध्ये विराजन्ते। प्रणमामि। एको गंगाधरो लोके सर्वकल्याणकारकः, अपरः सुकविः कश्चित् श्रेयसे समुपस्थितः। काव्यामृतघटं पीत्वा पातकगरलं स्वरं पीयते येन हर्षेण सोऽस्ति गंगाधरः कवि। पीयते येन हर्षेण सोऽस्ति गंगाधरः कवि। अस्माकं मध्ये विराजन्ते गंगाधर सिंह महाशयाः संस्कृत प्रवक्ता पदलंकुरमाणाः सन्ति। एते आदरेण आह्वयामि काव्यपाठाय। स्वागतम्।
हाँ बोलो। तदनन्तरं विद्वान् महोदयानां काव्यपाठः भविष्यति। परम अनन्तरं श्रद्धेय सुशील कुमार जी संयोजक महोदया, परम श्रद्धेय परमेश कुमार शर्मा जी अध्यक्ष है महोदय है, मैं गंगाधर सिंह पहली बार माननीय विपिन कुमार द्विवेदी जी के सानिध्य में आकर इस काव्य पाठ में सम्मिलित हो रहा हूँ और आशा करता हूँ कि कुछ आपके सामने प्रस्तुत करूं, क्योंकि पहली बार है और कुछ त्रुटियां भी हो सकती हैं, क्योंकि जब पहली बार कोई इसमें सम्मिलित होता है तो कहीं ना कोई कमी होती है। इसके लिए मैं क्षमा चाहूंगा। इस समय विदेश में कोरोना का प्रसार फैल रहा, हाथ पैर फैल रहे हैं। जिस समय कोरोना अपने चरम सीमा पर था और मोदी जी जो है सबसे निवेदन कर रहे थे कि आप लोग सब अपने घर के अंदर रहिए, कोई बाहर नहीं निकलना। इस संदर्भ में कुछ पंक्तियां मैं आपके सामने प्रस्तुत करता हूं। अपने घर के अंदर रहना, बाहर निकलो ना। अपने घर के अंदर रहना, बाहर निकलो ना। देश से भागी भैया तब ही कोरोना। अपने घर के अंदर रहना, बाहर निकलो ना। ओ देश में देखो कैसा मचा हाहाकार है। कोरोना से मर रहे ललना हमार है। कोरोना से मर रहे ललना हमार है। लाशों के ढेर लगे बचाए बचे ना। अपने घर के अंदर रहना, बाहर निकलो ना। देश से भागी भैया तब ही कोरोना। अपने घर के अंदर रहना, बाहर निकलो ना। कोई इटली अमेरिका के कैसे बुरे हाल हैं। इटली अमेरिका के कैसे बुरे हाल हैं। कोशिशें नाकाम सारे बेहाल हैं। कोशिशें बेकार सारे बेहाल हैं। वाह वाह। लाखों की जान गई बचाए बचीना। लाशों के ढेर लागे जलाए जलीना। अपने घर के अंदर रहना, बाहर निकलो ना। आगे है, दिल्ली और गुजरात क्या बम्बई लाचार है। दिल्ली गुजरात क्या बम्बई लाचार है। इंदौर की हालत देखो कितनी बेकार है। इंदौर की हालत देखो कितनी बेकार है। बिहार का वुहान जैसा कहीं हाल होना। अपने घर के अंदर रहना, बाहर निकलो ना। देश से भागी भैया तब ही वाह। कोरोना। आगे की पंक्ति है, संकट के दौर में अच्छे नहीं योग हैं। संकट के दौर में अच्छे नहीं योग हैं। साधन है सबके घर में फिर भी कैसे लोग हैं। साधन है सबके घर में फिर भी कैसे लोग हैं। रामायण महाभारत देखो चाहे पड़े सोना। देश से भागी भैया तब ही करो ना। अपने घर के अंदर रहना, बाहर निकलो ना। देश से भागी भैया तब ही करो ना। वाह, बहुत सुंदर बहुत सुंदर। आगे की पंक्तियां हैं, नियमों का पालन करो कुछ ही दिन की बात है। नियमों का पालन करो कुछ ही दिन की बात है। देश से कोरोना या भी भाग चला जाता है। देश से कोरोना या भी देखो चला जाता है। गंगाधर का कहना मानो धोखे में रहे ना। मोदी जी का दोष इसमें कोई फिर कहो ना। अपने घर के अंदर रहना, बाहर निकलो बहुत बढ़िया, बहुत ना। सुंदर, बहुत सुंदर। देश से भागी भैया तब ही कोरोना।
अपने घर के अंदर रहना, बाहर निकलो ना। शोभनम शोभनम महोदय, बहुत बहुत शोभनम। सुंदरतया साधितं भवद्भिः। आगे आगे कुछ पंक्तियां मैं प्रस्तुत कर रहा हूँ। मानो जो है हाँ। प्राचीन सभ्यता को छोड़कर किस तरह से आज नई विचारधाराएं नई फैशन के दौर से गुजर रहा है, जिसमें समस्त समुदाय जुड़े हुए हैं। बदल गया समय कैसा है आज, बदल गया समय कैसा है आज कि लोग फैशन पे मरे जाते हैं। बदल गया समय कैसा कि आज लोग फैशन पे मरे जाते हैं। और चला आज कैसा पहनावा कि अंग पूरा का पूरा दिखाते हैं। वाह कैसा चला सुंदरम आज सुंदरम। पहनावा कि अंग पूरा का पूरा दिखाता है। ब्राह्मण आज पतित हो रहा, ब्राह्मण आज पतित हो रहा, बैठ मांस मछली खाता है और धर्म कर्म छोड़ के अपनी मदिरा चिल्लाता है। धर्म कर्म छोड़ के अपनी मदिरा चिल्लाता है। छत्रिन का आज पता नहीं, छत्रिन का आज पता नहीं, ना छत्री पनो दिखाता है। छत्रिन का आज पता नहीं, ना छत्री पनो दिखाता है। और गौतम रायदास बने चौहान लोनियो लिखाता है। गौतम रायदास बने चौहान लोनियो लिखाता है। यादो था हीरा कभी, यादो था हीरा कभी, आज अहीर कहा जाता है। कहीं इनकी न बनी कबहू आपस में, जैसे कुत्ता का देख का कुत्ता गुर्राता है। वाह हर सुंदरम जन आज सुंदरम। फल फूल रहा, ये समय की सौगात है। हर जन आज फल फूल रहा, ये समय की सौगात है। जो पहले रहे देश के कर्णधार, आज बैठे कुम्हलात हैं। कहे गंगाधर बैठो चुपके मन मसोच कर, कहे गंगाधर बैठो चुपके मन मसोच कर, अबे समय अच्छा न दिखाता है। अब विद्वान की आज का तो नहीं 420 पूजे जाते हैं। विद्वान की आज का तो नहीं 420 पूजे जाते हैं। वाह, बहुत सुंदर, बहुत सुंदर। शोभनम शोभनम। ठीक। बहुत सुंदर रीत्या गंगाधर महोदयेन काव्यपाठं कृतं। मातृभाषायां भावपूर्णं भवद्भिः श्रावितं काव्यपाठः। अवधी भाषायामपि ये भावाः अस्माभिः श्रुता अभिनन्दनीयाः वन्दनीयाः सन्ति। तेषां मनसि ये विचाराः सन्ति, तान् विचारान् प्रति आदरं व्याहरामि। अस्माकं मध्ये विराजन्ते अस्माकं मित्रमणयः श्री हेमचंद्र बेलवाल महोदयः मध्ये किंचित बाधा आम पद्यद्वयेन आवाहनं पुनः करोमि। मित्रमणयः सन्ति। हेमचंद्र महाभागे देवभूमि निवासकः, कविता वनिता करता लोको हृदय नंदकः, कविता यस्य वै पेया नरी नृत्यति मंजुला, जिह्वाग्रे सतां नित्यं काव्यपाठाय तं ब्रुवे। सादरं प्रार्थ्यन्ते काव्यपाठाय बेलवाल महोदयाः विराजन्ते, अस्माभिः श्रोष्यन्ति। सादरं नमामि। अद्यतन कार्यक्रमे द्विधा आहूतोऽहम्। एकधा पर्वत भूभागे भवामि, अतः संपर्क जाल बाधा कारणात् अनुपस्थितः। पुनः इदानीम् उपस्थितः। कार्यक्रमस्य अस्य अध्यक्षं निर्वहन्ति अस्माकं मित्रवराः समादरणीयाः परमेशः संचालकाः संयोजकाश्च सन्ति
अस्माकं मित्रवराः सुशील तिवारी महोदयाः पुनश्च सद्य एव काव्यपाठात् निवृत्तः अद्य कार्यक्रमेण अनेन मित्राणि मेलितानि इति अतीव भवामि। प्रथमम् इदं संस्कृत युवकवि सम्मेलनम् एतेन प्रकल्पेन संस्कृत प्रधीश इति समूह तन्त्रे प्रसार्यते। अहमद्य आहूतः अतः अतीव प्रसन्नः। सम्प्रति भारत वंदना पूर्व एकं काव्यं श्रावयितुम् इच्छामि। शीर्षकम् अस्ति भारत भूमिः सुशोभते। शोभनं शोभनं। निर्मल गंगा जलपूता, निर्मल गंगा जलपूता, हिमालयस्याश्रयभूता, तपोधनानां तपःस्थली, भारत भूमिः सुशोभते, भारत भूमिः सुशोभते। निर्मल गंगा जलपूता, हिमालयस्याश्रयभूता, तपोधनानां तपःस्थली, भारत भूमिः सुशोभते, भारत भूमिः सुशोभते। सुंदर पुष्प सुसज्जिता, कानन वृक्षक मंडिता, अनेक रत्न विभूषिता, भारत भूमिः सुशोभते, भारत भूमिः सुशोभते। चंदन गंध सुगंधिता, शीतल वायु सुवासिता, दिव्य पर्वतैरलंकृता, भारत भूमिः सुशोभते, भारत भूमिः सुशोभते। वीर पूज देव पूजकैः सुपूजिता, देव पूजकैः सुपूजिता, विश्ववितानेषु चर्चिता, वीर सैनिकैः सुसेविता, भारत भूमिः सुशोभते, भारत भूमिः सुशोभते। सत्पुरुषाणां कृतिस्थली, सुंदर संस्कृति समाश्रिता, संस्कृत भाषा श्रिता शुभा, भारत भूमिः सुशोभते, भारत भूमिः सुशोभते। निर्मल गंगा जलपूता, हिमालयस्याश्रयभूता, तपोधनानां तपःस्थली, भारत भूमिः सुशोभते, भारत भूमिः सुशोभते, भारत भूमिः सुशोभते। इदं भारत वंदना पूर्वकम् एकं प्रथमं काव्यम् आसीत्। आम्, सम्प्रति किञ्चित् श्रावयितुम् इच्छामि, निमेषद्वये निमेषत्रये वा। सद्यः एव गंगाधर महोदय श्रुता, अहं तु पर्वते वसामि, यत् विचार्य गंगाधरः हिमालये वसति इति। अहम् अन्वेष्टुम् अत्र पर्वते आगतः, किञ्च गंगाधर महोदय तु हरिद्वारे गतः, हरिद्वारं प्रति गतः। ततः पूर्वं विपिन द्विवेदी महोदय अपि आसन्, बहु मधुर सुकण्ठः सः मित्रवरः। किंचित अहमपि यथा कथंचित श्रावयितुम् इच्छामि। अस्माकं गावः सर्वस्वम् इति शीर्षकम्। बाल्ये पितृ
पित्रा निर्दिष्टोऽहं गा आदायारण्यं यातः प्रातः कालात् सायं यावत् ताभिर्मे कालः संयातः। बाल्ये पित्रा निर्दिष्टोऽहं गा आदायारण्यं यातः प्रातः कालात् सायं यावत् ताभिर्मे कालः संयातः। नैजं कष्टं नो दृष्टं वै गोसेवायां संलग्नेन स्निग्धच्छायायान्ता नीत्वा ताभ्यो दत्तं शष्पं स्वादु ताभ्यो दत्तं शष्पं स्वादु। पुनः स्थितः स्थितमुच्चलितः प्रयातम् इति अनुसरण पूर्वकं गावो याता अग्रे चेत् नूनं यातो हम तत्पृष्ठे दत्वा घासं भोज्यं तासाम् आनन्दं नित्यं प्राप्नोमि दत्वा घासं भोज्यं तासाम् आनन्दं नित्यं प्राप्नोमि। गोष्ठे गोभिर्गीतं गायन् शान्तिं प्रीतिं शरमाप्नोमि गोवैशिष्ट्यं जाने सम्यक् मत्संसारो गोशालैषा मत्संसारो गोशालैषा। गेहद्वारं शुद्धं कुर्वे गेहद्वारं शुद्धं कुर्वे गव्यं नीत्वा प्रायः प्रातः धन्यो जातो भूमावश्यां ताएवाहं दर्शं दर्शं धन्यो जातो भूमावश्यां ताएवाहं दर्शं दर्शम्। इतोपि पद्यद्वयम् एतत् क्रमे श्रावयामि। राजानो गोसेवां कृत्वा तत्र दिलीप प्रकरणे राजानो गोसेवां कृत्वा प्राप्यं प्राप्या भुवन् प्रीताः अन्ये ये केऽपि स्युस्तेऽपि प्रीता जाताः गासेवित्वा प्रीताः जाताः गासेवित्वा। पुनश्च गोमाहात्म्यम्। गावो भक्तिर्गावः शक्तिर्गावः सेवा गावः पूजा गावः प्रीतिर्गावः प्राणा अस्माकं गावः सर्वस्वम् अस्माकं गावः सर्वस्वम्। गावः सेव्या गावः पूज्या गावः स्मर्या गावो रक्षा गोशब्दो वक्तव्यो नित्यं गावो ध्यातव्या लोकेऽस्मिन् गावो ध्यातव्या लोकेऽस्मिन्। गोसेवैवास्माकं कार्यं गोसेवैवास्माकं लक्ष्यं गोसेवैवास्माकं वृत्तिः गोसेवैवास्माकं धर्मः गोसेवैवास्माकं धर्मः। मित्राणि, अद्य काव्यद्वयेन अहम् उपस्थितः। मित्रवरैश्च मिलित्वा अहम् आहूतः इति सन्तोषम् अनुभवामि। धन्यवादः। कदाचित् पुनः स्थास्यामि। प्रणामः। अवश्यमेव महोदय, बहु शोभनं स्वागतं भवतां मधुररीत्या वयं सर्वे श्रुतवन्तः भवतां काव्यपाठं। गावो विश्वस्य मातरम् गावो विश्वस्य मातरं सुन्दररीत्या गोसेवा विषयकं पद्यं भवद्भिः श्रुतं। तदनन्तरम् अस्माकं मध्ये विराजन्ते जम्मू प्रदेशे इदानीं सन्ति एते श्री पंकज महोदयाः पद्यद्वयेन आकारयामि, आवाहनं च करोमि काव्यपाठाय। जम्मू प्रदेशवासस्था पंकजोऽभिनवः कविः जम्मू प्रदेशवासस्थः पंकजोऽभिनवः कविः।
काव्यज्ञः काव्यकर्ता च काव्यमग्नमनाः सुधीः काव्यपाठाय तं भारतं निवेदयामि सादरम् कृत्वा मुदा सुपाठं न चानुगृह्णन्तु साम्प्रतम् सादरम् आकारयामि पंकज महोदयाय काव्यपाठाय अस्माकं मध्ये विराजन्ते स्वागतमस्ति मित्रमणयः सन्ति पंकज महोदय साध्यक्षं सभां नौमि अध्यक्ष पदम् अलङ्कुर्वाणः वर्तन्ते अस्मद्गुरवः। तेभ्यः साधुवादाः वितनो उपस्थिता सर्वेपि कवयः तेषां काव्यपाठं श्रुतः अस्मि। पुनः अत्र तदर्थम् एकाम् उपस्थापयामि। तु तावत् मधुरः न वर्तते, तथापि सरलरीत्या एव कविता उपस्थाप्यते। युवभारते नवमानवता इति शीर्षकं वर्तते। ध्वनि आगच्छति वा एकवारं वदन्तु। आं श्रावयन्तु श्रावयन्तु। अस्तु, श्रावयन्तु आगच्छति ध्वनिः। युवभारते नवमानवता अभिवर्धते तु नितरां सततं भुवि मानवस्य धनलोलुपता धनलिप्सया च विगतास्ति सखे मम भारतस्य शुभमानवता मम भारतस्य शुभमानवता भारतस्य मानवता धनलिप्सया गता कटुभाषणं हि वचनेषु सदा कटुभाषणं हि वचनेषु सदा युव भारते शक्तिमुखे कटुभाषणं हि वचनेषु सदा इव भारते तु इव शक्तिमुखे कटुभाषणेन परुता कटुता कटुभाषणेन परुता जगति पीडनं भुवि सतां भवति अधुना क्रियते कथं जगति मानवता भुवि नितरां विकास भुवि मध्यवत् प्रतिदिनं सरति नितरां विकास पथे भाति सखे कलिकाल पाश सुदृढ़ास्ति च या युव भारतस्य नवमानवता मानवेषु मानवीय भावाः न दृश्यन्ते सम्प्रति सर्वत्र अत्याचारः दृश्यते तस्मात् कीदृशः कुप्रभावः जातः वर्तते तस्मिन् विषये वर्णनं प्राप्यते। अग्रे अपि शृण्वन्तु। निज सौख्य कर्मणि च भोग करी का मानवता निज सख्य कर्मणि च भोग करी कलिकालवत्तु सुख नाश करी अधिकार वार बहुला जयति युव भारतस्य नवमानवता अविवेकवत्तु नय नाश करी धन लोलुपा अनृत निवास करी भुवि मध्य मदहास करी युव सुंदरम सौरवेषु रसरूपहति सुरूपहति ललना नवरूप नाश बहुला नवमानवता युव भारत ईशपानवत्तु नरनाशवती
नरनाश कर्मणि च याजयति इव भारतस्य नवमानवता इव भारतस्य नवमानवता। भुवि धर्म कर्म गति लोप करी बहुधा सुशांत हृदि कोप करी इह लोभ कोप बहुला जयति इव भारतस्य नवमानवता इव भारतस्य नवमानवता। अंतिमम् अस्ति अतीव रम्यम्। हित रीति धन लोपमति हित रीति नीति धन लोपमति असुरादि सेवित कुमार्ग गति धन लोप कर्मणि च याजयति इव भारतस्य नवमानवता इव भारतस्य नवमानवता। सर्वेभ्यो धन्यवादः। पुनरेकवारं नमांसि विरामि धन्यवादः। शोभनं साधु साधु महोदय, बहु सुंदरतया अस्माभिः श्रुतः काव्यपाठः। अनन्तरम् अस्माकं मध्ये विराजन्ते अध्यक्षपद अलङ्कुर्माणाः अस्माकं मित्रमणयः डॉक्टर परमेश कुमार शर्मा महाशयाः पद्यद्वयेन आकारयामि काव्यपाठाय तथा च अध्यक्षीय उद्बोधनाय च देहल्यां कृतवासोऽय शिक्षाशास्त्र विचक्षणः देहल्यां कृतवासोऽय शिक्षाशास्त्र विचक्षणः संतस्य प्रचारेषु बद्धकटिः प्रकाशने नम्रोति सरलो वाग्मी काव्यामृत पिपासुकः नम्रोति सरलो वाग्मी काव्यामृत पिपासुकः कार्यक्रमे व्ययोध्यक्षः काव्यपाठाय तं ब्रुवे। अस्माकं मध्ये विराजन्ते डॉक्टर परमेश कुमार शर्मा महाशयाः जे अस्य कार्यक्रमस्य सूत्रधाराः सन्ति, जेषां परिश्रमेण एषः कार्यक्रमः आयोजितः। अस्माभिः संस्कृत भाषा प्रचाराय प्रसाराय कटिबद्धाः भवामः इति धिया विचिन्त्य पूर्ण अहं कारयामि काव्यस्य उद्बोधनाय अध्वर्याः सन्ति डॉक्टर परमेश कुमार महाशया। समेभ्यः कविभ्यः ध्वनि आगच्छति खलु? आम्, समेभ्यः कविभ्यः मम भूयांसि नमांसि। वयम् अस्मिन् अवसरे अत्यन्तं भाग्यम् अनुमोदयामः यत् अस्माकं मित्रमणयः श्रीमन्तः सुशील तिवारी महाशयाः एतत् कवि सम्मेलनं महता परिश्रमेण संयोजितवन्तः। तेषां बहुकालात् यः आसीत् एवं कवि सम्मेलनम् अस्माभिः प्रतिमासं चालनीयम्, येन वयं किञ्चित् संस्कृतप्रचारदृष्ट्या आत्मनः विकासदृष्ट्या नूतन साहित्यसर्जनदृष्ट्या किमपि कर्तुं शक्नुयामः। तो तदर्थं वयं सर्वाभिः भाषाभिः संस्कृतस्य एतत् प्रणयनं यथा जायेत तदर्थम् अस्माभिः अयं पदक्षेपः समारब्धः वर्तते। अत्र अस्मिन् कविसंवादे महान्तः कवयः, देशस्य प्रतिष्ठिताः कवयः समेपि समुपस्थिताः वर्तन्ते। अस्माकं डॉक्टर सुशील तिवारी महोदयः अस्ति वा, डॉक्टर हेमचंद्र बेलवाल महोदयः अस्माकम् अत्यंत गभीरः कविः अस्ति, भिन्न विभिन्न पुरस्कारैः पुरस्कृतः वर्तते।
अस्माकं डॉक्टर विपिन कुमार द्विवेदी महोदयः, सोपी महोदयः अनेकैः पुरस्कारैः पुरस्कृतः वर्तते। तथैव अस्माकं पंकज महोदयः अनेक पुरस्कारैः विभूषितः इदानीं जम्मू परिसरं सम्पोषयति स्वज्ञानदानेन। वयं सर्वेपि धन्याः स्मः। एवं अवसरं वयं प्राप्तवन्तः। विशिष्य मम तु एवमेव कथनमस्ति, भगवतः आस्वादनं वयं कुर्याम, तदर्थम् अस्माभिः कश्चन पदक्षेपः करणीयः अस्ति। तव कथामृतं तप्त जीवनं कविभिरीडितं कल्मषापः। भगवतः स्वरूपस्य वयं वर्णनं कर्तुं शक्नुयाम इत्यैव अस्ति अस्माकं जीवनस्य परम दार्ढ्यं लक्ष्यम्। संस्कृतस्य प्रचारदृष्ट्या, मानवतायाः संरक्षणदृष्ट्या, उत्तमगुणानां समाजे आनयनदृष्ट्या यदि वयं किमपि कर्तुं शक्ष्यामः तर्हि अस्माकं जीवनं धन्यतां गच्छति। भागवतस्य एनमेव श्लोकं भवतां समीक्षां पुरस्तात् उपस्थाप्य आत्मनः विषयं सम्पोषयिष्यामि। तव कथामृतं तप्त जीवनं कविभिरीडितं कल्मषापः। श्रवणमङ्गलम् श्रीमदाततं भुवि गणन्ति ते भूरिदा जना, भुवि गणन्ति ते भूरिदा जना। यत्र सामान्यः जनः गन्तुं न शक्नोति तत्र स्थित्वा कवयः चिन्तनं कुर्वन्ति, लेखनं चालयन्ति। तो एवं भूतान् कवीन् दृष्ट्वा अत्यन्तं विषीदामः वयं, यतः अस्माकं मित्राणि एवं काव्यानि रचित्वा समाजसेवायां प्रस्तुवन्ति इति अस्माकं समेषामपि गौरवविषयः। अहं तु न कविः, किन्तु अस्माकम् आचार्य सुशील वर्येण अहम् आदिष्टः। तदर्थम् अन्येषां कवीनां, व्यासादीनां कवीनां कवितां श्रावयितुं शक्नोमि। तदर्थमेव गोपीगीतस्य एकं पद्यं भवतां समेषां पुरस्तात् निवेद्य भवतः सर्वान् प्रणम्य एवमेव अन्येपि अस्माभिः सुकवयः सम्प्रेरणीयः इति विनिवेद्य आत्मनः विषयं समर्पयामि। भवतः सर्वान् प्रणमामि। भवन्तः एवं काव्यबलेन प्राचीन परंपरां पुनः एकवारं भारते आनयन्तः सन्ति, कविताः कुर्वन्तः सन्ति। एतत् अस्माकं समेषामपि पोषणविषयः अस्ति। एवमेव वयं सर्वे संस्कृतसेवायां रताः भविष्यामः इत्यैव अस्माकं लक्ष्यमपि अस्ति, अस्माकं कर्तव्यमपि अस्ति इत्यैव विनिवेद्य जयतु संस्कृतं, जयतु भारतं, पठत संस्कृतं, लिखत संस्कृतं। नमो नमः। नमस्कार। शोभनं महोदयः, अहम् एकं निवेदनं करोमि अध्यक्ष महोदयाय। एषः कार्यक्रमः मासं मासं प्रतिमासं गच्छेत् इति अस्माकं लक्ष्यं। ये देशस्य कोणे कोणे स्थिताः सन्ति सुकवयः युवानः, तेषां कथं संस्कृत प्रचारे, संस्कृत सेवायां कथं योगदानं भवेत् इति करणीयम् अस्ति, अस्माकं लक्ष्यम् अस्ति। अस्मिन् उद्देश्ये भवतां योगदानं महत्वपूर्णम् अस्ति। यथा भवन्तः दूरदर्शन माध्यमेन समाचार, संस्कृत समाचार प्रवाचकाः अपि सन्ति। अहं निवेदनं करोमि, महोदयाः अस्मिन् महत्वपूर्ण उद्देश्ये
भवतां सहयोगः अस्माभिः मिलिष्यति इति कामना अस्ति, आशा अपि अस्ति। अवश्यमेव प्रतिमासे एषः कार्यक्रमः आयोजितः भविष्यति। अस्माकं मध्ये ये समुपस्थिताः सन्ति युवानः कवयः, तेषां समेषां कवीनां सुस्वागतं, वन्दनम्, अभिनन्दनं च करोमि। अन्ते ऐक्यमन्त्रेण कार्यक्रमस्य समापनं भविष्यति। सर्वे सहैव वदिष्यन्ति। यतो यतः समीहते ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो अभयं पशुभ्यः शान्ति शान्ति शान्तिः। सर्वेभ्यो नमो नमः।